अस्तु मङ्गलाचरणं कुर्मः। ॐ विश्वमानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च नमः पाणिनिकात्यायन पतञ्जलिभ्यः। अस्तु मान्यः, अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य तत्र प्रथमकाण्डस्य प्रथमं स्वर्गवर्गं पठन्तः स्मः। अस्य अस्माकं क्रमे 38 पाठः गतपाठः प्रवृत्तः। तत्र कार्तिकेयस्य 17 नामसु कार्तिकेयो महासेनः, शरजन्मा षडाननः, पार्वतीनन्दनस्कन्दः, सेनानीरग्निभूर्गुहः इति एतेन पद्येन कानिचन नामानि पठितानि। इदानीं तावत् अस्माकं क्रमे 39 पाठः तत्र अस्य स्वर्गवर्गस्य आरब्धो भवति। तत्र 17 नामसु अन्यानि यानि नामानि अवशिष्टानि तानि अग्रिमेण पद्येन अद्य सव्युत्पत्तिकानि विचारयिष्यन्ते। तत्र पद्यमित्थं बाहुलेयस्तारकज्जित् विशाखशिखिवाहनः षाण्मातुरः कुमारः क्रौञ्च कुमारः क्रौञ्चदारणः। इमानि क्रमशः अत्र कानिचन नामानि भवन्ति। तथा हि भानुजीदीक्षितवर्येण कृतां व्याख्यामनुसरन्तः अग्रे गच्छामः। महोदयः तत्र बाहुलेयः इति एतद्विषये किं कथयति पश्यन्तु। बहुलानां तन्नाम कृत्तिकानाम् अपत्यम्। नाम बहुलशब्दः कृत्तिकानां कृते अपि प्रयुज्यते। कृत्तिकाशब्दविचारः च कार्तिकेयः इति नामकथनसमये जातः। गते पाठे काचित् पौराणिककथा चर्चा अपि जाता, यत् कथं सः तस्य पोषणं कृत्तिकाभिरपि संरक्षणं वा कृत्तिकाभिरपि कृतम् इति कृत्वा तासां कृत्तिकानाम् एषः अपत्यं भवति। ताः च कृत्तिकाः बहुलपदवाच्याः अपि सन्ति। ला आदाने बहु लाति अथवा लान्ति याः ताः बहुलाः कृत्तिकाः, तासाम् अपत्यम् इत्यर्थे तत्र बहु तत्र बहुल इति शब्दात् स्त्रीभ्यो ढक् इति कथयति अग्रे। इत्यनेन सूत्रेण तत्र बहुला इति स्त्रीप्रत्ययान्तात् शब्दात् धक् इति
प्रत्ययः भवति। ढकः कित्वात् किति चैत्यनेन आदिवृद्धिः भवति बकारोत्तरवर्तिनः अकारस्य आरूपेण परिवर्तनं जायते। बाहुला ढ आयने यीनीयः फडघजघां प्रत्ययादीनामिति सूत्रेण ढस्य ए आदेशः जायते। किञ्च यस्येति चैत्यनेन लकारोत्तरवर्तिनः आकारः यः सः लुप्यते। बाहुल एय बाहुलेय ततः विभक्तिकार्ये कृते बाहुलेयः इति प्रयोगः सिद्धः भवति। बहुशब्दस्तु यथाक्रमम् अग्रे व्याख्यास्यते। तत्र बहि वृद्धौ इति इदित् धातुः भवति। बङ्हते बङ्हेते बृंहन्ते इत्यादीनि रूपाणि भवन्ति। तत्र लङ्घि बङ्ह्योर्नलोपश्च इत्यादि उणादिसूत्रेण कुप्रत्ययः नलोपश्च भवति इति सर्वं यदा स्वातन्त्र्येण बहुशब्दः तत्र अग्रे पठिष्यते तत्र विचारयिष्यामः। एवं रीत्या बाहुलेयः इत्यपि कार्तिकेयस्य पार्वतीनन्दनस्य किञ्चन नाम भवति। नामान्तरमग्रे अस्ति तारकजित् इति। तत्र तद्विषये कथयति। आम् वंशी महोदय। सुप्रभातं महोदय, श्रूयते वा? आ, कृपया भवत्याः वाल्यूम् अधिकं करोतु। एवं तत्र आञ्जनेयः वैनतेयः एते शब्दाः अपि आमां एवम् एवमेव स्त्रीभ्यो ढक् एवम् एवम् अस्ति अस्ति। अपत्यार्थकः ढक्। ओ एवम् अस्ति। आम् परन्तु तत्र स्त्रीभ्यो ढक् इति उक्तं, स्त्रीभ्यो ढक् इति नाम स्त्रीप्रत्ययात् परे स्त्रीशब्दात् परे एव ढक् प्रत्ययः भवति किल, नास्ति वा? आम् आम् नाम तत्र स्त्रीप्रत्ययान्तः यः शब्दः तस्मात् ढक् अञ्जनी, हा अञ्जनी अञ्जनेयः इति भवति। अञ्जन्याः पुत्रः हा, आञ्जनेयः विनतायाः पुत्रः वैन वैनतेयः एवम् अस्ति अस्ति। एवम् ततः तारकजित् इति उच्यते खलु। तत्र विग्रहः उक्तः पश्यन्तु तारकं जयति इति। हम्म, प्रकृते तारकः कश्चन असुरविशेषः कुख्यातः पुराणादिषु आ, तं जयति युद्धादिषु तस्य पराजयं करोति। अतः तारक इति कर्मण्युपपदे जी धातोः अत्र क्विप् प्रत्ययः अवगन्तव्यः। सत्सु द्विषद्रुह दुह युज विद भिद छेद जी। जी धातुः अपि तत्र अस्ति। नीराजामुपसर्गेऽपि क्विप् एवं समग्रं सूत्रं भवति तत्र क्विपि। क्विपः च सर्वलोपः प्रसिद्धः एव भवन्तः जानीयुः। अतः तारक जी क्विप् क्विप् कृत् अतः कृदन्तत्वात् प्रातिपदिकत्वं तारक जी इति भजते। ततः आम् ततः पूर्वम् एतदपि करणीयं ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः अपि अत्र करणीयः। तारक जि तुकः त् अवशिष्यते तारक जित् इति सिद्ध्यति। तारक जित् तारक जिद् तारक जितौ तारक जितः इत्यादीनि अत्र रूपाणि भवन्ति। तत्र तारकशब्दस्तु यथाक्रमम् अग्रे विचारयिष्यते एव। तृप्लवनसन्तरणयाः इत्यादि धातुद्वारा तत्र अणुलन्तः तारकशब्दः णिजन्तात् भवति। तत्र इन्द्रशत्रुषु ये असुराः तेषु अयमपि कश्चन अन्यतमः भवति। भवतु अग्रिमं तस्य अभिधानं दृश्यते विशाखः इति। तद्विषये किं कथयति। पश्यन्तु विशाखति नाम
वि उपसर्गपूर्वकात् अत्र शाघ्र इति व्याप्त्यर्थकः धातुरस्ति। तर्हि वि उपसर्गपूर्वकात् शाख्रिति हृदित् अस्ति धातुः। अस्य ऋकारस्य इतसंज्ञत्वात् लोपः भवति। अतः वि शाख भ्वादिगणीयः एष धातुः। अतः शाखति शाखतः शाखन्ति इत्याद्येवं रूपाणि भवन्ति। तर्हि वि उपसर्गपूर्वकात् शाखधातोः नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन अच् प्रत्ययः भवति कर्तृर्थे। नाम यः व्याप्तिं करोति, सर्वत्र व्यापकः भवति, तद्भक्तानां संरक्षणाय धर्मरक्षणाय वा व्यापकः भवति, तादृशः सः विशाखोऽपि अस्ति इति भावः। प्रकारान्तरेणापि यत्र व्युत्पत्तिरुच्यते विशाखायां जात इति वा, नाम विशाखाख्ये नक्षत्रे एषः जातः। अतः तत्र सन्धिवेलाद्रितु इति तत्र किमुच्यते, अण इति प्रत्ययः उच्यते। एषः अण तत्र तत्र जातः इति अर्थे विधीयते। तत्र सन्धिवेला नक्षत्रे, नक्षत्र कथमस्ति समग्रं सूत्रं, सन्धिवेला अथवा नैव अस्ति तु सूत्रमेव, सन्धिवेला धृतुनक्षत्रेभ्योऽण इति प्रायः स्मरन्नस्मि, तथापि एकवारं पश्यामः। सन्धिवेला द्युतु, सन्धिवेला ऋतु नक्षत्र एतद्वाचिभ्यः अण प्रत्ययः तत्र जातः इति अर्थे भवति इति भावः। सन्धिवेला द्युतु किमर्थं न दर्शयति, वेला सन्धि, अच्छा नकारः नासीत्, सन्धिवेला द्युतुनक्षत्रेभ्यः सम्यगेव स्मृतम्। एतेन तत्र जातः इत्यर्थे अणप्रत्ययः भवति, विशाखा इति नक्षत्रे जातः इति। एवं तर्हि यदि अण जातः विशाखा इत्यस्मात्, तर्हि अण तुणित् अस्ति, आदिवृद्धिः अपि स्यात् खलु। हम्म। परन्तु अत्र किं भवति पश्यन्तु, इति अणः नाम तत्र जातः इत्यर्थे सन्धिवेलाद्युतनक्षत्रेभ्यो इत्यनेन यः अण विहितः तस्य शविष्ठा फाल्गुनी समग्रं सूत्रं भवति। शविष्ठा फल्गन्यनुराधा स्वातितिष्य पुनर्वसु हस्तविशाखाषाढः बहुला लुकु, अनेन सूत्रेण अणः लुक् भवति। लुकि तु तत्र आदिवृद्धिः न भवति इति तत्र विशेषः। अतः विशाखः इति प्रयोगः एवं रीत्या व्युत्पत्तौ अपि सिद्ध्यति, यद्यपि तद्धितप्रत्ययः अत्र लुकं प्राप्नोत्, तथापि तस्य प्रत्ययलक्षणेन अर्थस्तु तत्र तिष्ठत्येव। प्रत्ययलक्षणं पुरस्कृत्य तत्र अर्थः तु तस्य तिष्ठति एव। इत्यादिना लुकि लुक् तद्धित लुकि, लुक् तद्धित लुकि किं कथयति पश्यामः। किमर्थमेतदुक्तवान्? स्त्रीग्रहणमनु अस्तु, पूर्वेण लुग् विधिः तद्धित लुकि सति स्त्रीप्रत्ययस्य उपसर्जनस्य लुग् भवति। पञ्च इन्द्रियाणि देवताः अस्याः, स्त्रीप्रत्ययस्य लुग् भवति। तदेव विशाखा तावन्तमस्ति खलु। तत्र कथं व्युत्पत्तिः कृता पश्यन्तु, तत्र किं वक्तुम् इच्छति ग्रन्थकारः इति चेत् विशाखायां जातः इति अस्ति खलु। तर्हि तत्र जातः इत्यर्थे अणविहितः सन्धिवेलाद्युतनक्षत्रेभ्यो तस्य लुगपि कृतः। तर्हि विशाखा इति आकारान्तता खलु अवशिष्टा,
कथं विशाख इति अकारान्तता स्यात् इति चेत् लुक् तद्धितलुकि इत्यनेन तत्र स्त्रीप्रत्ययस्य लुक् भवति, तर्हि मूलप्रकृतिः एव अवशिष्यते विशाख। यथा अकारान्तात् खलु तत्र टाप् जातः, मूलप्रकृतिः यदा अवशिष्टा तदा विशाख इति लभ्यते। ततः नाम विशाखः इति रूपं सिद्धं भवति कार्तिकेयार्थे पुंसि। एवं रीत्या अत्र प्रक्रिया चिन्तनीया भवति। तर्हि द्विधा अत्र व्युत्पत्तिः अस्माभिः विचारिता। एका तु विशाखति इति विशाखः, किञ्च विशाखायां जातः सोऽपि विशाखः कार्तिकेयः भवति इति भावः इति। ततः अग्रिमं नाम भवति शिखिवाहनः। एतस्मिन् विषये कथयति व्याख्याता यत् शिखी तत्र वाहनं यस्य, अत्र पश्य, शिखी वाहनं यस्य, वाहनम् अस्य अथवा यस्य एवमपि शक्यते वक्तुम्। सः शिखिवाहनः भवति, बहुव्रीहिः अस्ति, कोऽपि क्लेशः नास्ति। शिखा अस्य अस्ति इत्यर्थे व्रीह्यादिभ्यश्च अनेन सूत्रेण तत्र इनि प्रत्ययः मतुबर्थे भवति। किञ्च शिखा शब्दस्तु शीं धातोः शीङो ह्रस्वश्च इति उणादिसूत्रेण खप् प्रत्यये ह्रस्वविधाने च सति सिद्ध्यति तावन्तः शिखा शब्दः। तस्मात् इनि प्रत्ययान्तः शिखी शिखिनौ शिखिनः इत्येवं रूपाणि सिद्धानि भवन्ति। मयूरस्य शिरसि शिखा विशेषः भवति खलु, अतः सः शिखी इति उच्यते। सम्यक्। वाहनशब्दः अपि अग्रे आगच्छेत्। ततः वहति अनेन इति करणार्थे ल्युट् प्रत्ययः भवति। वाहनमाहितात् इति सूत्रे निपातनवशात् तत्र उपधावृद्धिः श्रूयते। वः इत्यत्र अकारस्य आकारः, तत्सर्वं वाहनशब्दः यदा स्वतन्त्रेण अग्रे आगमिष्यति तत्र विचारयिष्यते। एवम् अत्र बहुरीहिः अवगन्तव्यः। सः मयूरे विषडयनं करोति, अतः तस्य एषा प्रसिद्धा आख्या। अग्रिमं नाम भवति षाण्मातुरः। पूर्वं द्वैमातुरः इति आगतं खलु, तद्वदेव अत्रापि रूपसिद्धिः। षण्णां मातॄणाम् अपत्यम् इति विग्रहे मातुरुतसङ्ख्यासम्भद्रपूर्वायाः अनेन सूत्रेण तत्र षण्मातृ इति वस्तुतः शश् आम् मातृ आम् इति अलौकिकविग्रहः अपि अत्र भवति। किञ्च तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तद्धितार्थे विवक्षिते तत्पुरुषसमासोऽपि भवति। संख्यापूर्वः तद्धितार्थतत्पुरुषसमासः। तथा मातुरुतसंख्यासम्भद्रपूर्वायाः इत्यनेन अपत्यार्थकः अण्, किञ्च मातृशब्दस्य ऋवर्णस्य स्थाने उदादेशः नाम उ इति आदेशः उरण् रपरः इति रपरः सन् प्रवर्तते। अतः शश् मातुर् आदिवृद्धिः शाशमातुर। ततः पूर्वं तत्र शश इत्यत्र शकारस्य जष्ट्वं सन्धिकार्यादिकं कृत्वा जष्ट्वेन ड आगच्छति, झलाञ्जषन्त षड् मातुर। तर्हि तत्र षड् मातुरः। ततः परम् अनुनासिकत्वं भवति, नकारस्य डकारस्य णकारः भवति, श यरोनुनासिकनुनासिको वा श हा डकारस्य णकार षण् मातुर आदिवृद्धि षाण् मातुर विभक्तिकार्ये कृते षाण् मातुरः इति रूपं सिद्धं भवति। तस्य षट् मातरः प्रसिद्धाः।
तासु इमाः अपि स्युः एताः काः अधुनैव चर्चिताः खलु कृत्तिकादयः पार्वती तु अस्ति एव एवम् ऐतिह्यमस्ति तस्य षट् मातरः अतः एष षाण्मातुरः काः काः इति विशेषेण परिगणनाय तु पुराणकथा आश्रयणीयः अग्रिमम् अस्ति शक्तिधरः तत्र मातृशब्दः औणादिकः तृच् प्रत्ययान्तः निपात्यते तत् अग्रे आगच्छति इति स्वातन्त्र्येण तस्य चर्चा भवेत् शशशब्दः तु अव्युत्पन्नः तत्र संख्याविशेषार्थवाचकः अस्तु अग्रे पश्यन्तु शक्तिधर इत्यत्र किं कथयति शक्तेः धरः एवं षष्ठीसमासः अत्र क्रियते तत्र शक् धातोः क्तिन् प्रत्ययः क्रियते यदि शक्तिशब्दः सिद्धः भवति धृ धातोः तत्र अच् प्रत्ययः धरति इति धरः नन्दिग्रहिपजादिभ्यः इत्यनेन अच् प्रत्ययः क्रियते तर्हि धरशब्दः सिद्धः भवति शक्तेः धरः शक्तिधर गङ्गायाः धरः गङ्गाधरः इति यथा तथा एवं षष्ठीसमासः एव च अत्र स्वीक्रियते प्रकृते उपपदसमासः स्वीकर्तुं न शक्यः यथा तत्र शक्तिं धरति तथा चेत् कर्मण्यण इत्यनेन अण स्यात् धातोः वृद्धिः स्यात् शक्तिधारः इति अनिष्टः प्रयोगः स्यात् शक्तिधारः अथवा गङ्गाधारः इत्यादयः प्रयोगाः अनिष्टाः एव इति कुतः अनभिधानात् इति कौमुद्यादिषु काशिकादिषु सविस्तरं ससिद्धान्तं च चर्च्यते अतः एतादृशस्थाने शक्ति नाम षष्ठीसमासः एव स्वीक्रियते शक्तेः धरः शक्तिधरः गङ्गायाः धरः गङ्गाधरः इत्येव अग्रे अग्रिमा आख्या अस्ति अस्य कुमारः इति कुमारकार्तिकेयः इत्यपि वदन्ति खलु तर्हि कुमारः इत्यत्र पश्यन्तु धातुरेव साक्षात् अस्ति चुरादिगणस्थः कुमारक्रीडायां क्रीडति गणेशेन सह अथवा क्रीडया एव दैत्यानपि हन्ति तत्र कथयति पचाद्यच नाम कुमारक्रीडायामिति स्वार्थनिजन्तात् चुरादिगणीयः धातुः स्वार्थण्यन्तः भवति स्वार्थनियन्तात् तत्र नन्दिग्रहीपचादिभिरणिन च इत्यनेन अच् प्रत्ययः भवति कुमार णिच् अच् कुमार इ अ अदन्तः एषः धातुः अतोलोपः इत्यनेन अकारस्य लोपः भवति कुमार इ अ णेर्णिट् इत्यनेन णेर्लोपः भवति कुमार अ कुमार इति रूपं सिद्धं भवति ततः कुत्सितः मारः अस्य इति एवमपि बहुव्रीहिः उच्यते प्रकारान्तरेण अत्र व्युत्पत्तिः उच्यते कुः पापे पदर्थयोः पापे अत्र मिस्प्रिण्टिङ्ग् अस्ति वा न ज्ञायते पापे पदर्थयोः अथवा ष स्यात् वा किं स्यात् कुः इति शब्दस्य अर्थः उक्तः अस्ति पापार्थे अपि भवति इति कुत्सितार्थः तु साक्षात् उक्तः एव अस्ति अत्र किञ्चित् पाठभेदः द्रष्टव्यः रामाश्रम्यः एतत् किं वक्तुम् इच्छति इति अस्तु तर्हि कुत्सितः मारः मारशब्दः तत्र कामार्थे अपि प्रयुज्यते अतः एवमपि व्युत्पाद्यते अर्थसङ्गतिः तु द्रष्टव्यम् इतोपि व्युत्पत्ति उच्यते कौ मारयति दुष्टान् कुशब्दः पृथिव्यर्थे अपि अस्ति अतः पृथिव्यां दुष्टान् मारयति इति कु उपपदे मृन् प्राणत्यागे इति धातोः तत्र
अण्यन्तात् पचाद्यचित्यनेन अच प्रत्यये सति अपि कुमार इति शब्दः सिद्धः भवति। एवं बहवः प्रकाराः सन्ति कुमारशब्दस्य साधनाय। यः कोऽपि तत्र प्रकारं स्वीकृत्य व्युत्पादयितुं शक्नुमः। परन्तु सः प्रकारः शास्त्रीयः तु स्यादेव, यथा ग्रन्थकारः व्याख्याता कथयन् अस्ति। ततः अस्ति क्रौञ्चधारणः इति। तत्र किं कथयति इति पश्यामः। कृञ्चेः क्विन् ऋत्विगदद्रिगस्रगदिगूष्णिगञ्च कृञ्चाञ्च प्रायः एतेन सूत्रेण क्विन् भवति। सः सर्वलोपः कृञ्च धातुः। क्विन् कृत् अथ कृदन्तत्वात् कृञ्च इत्यस्य प्रातिपदिकत्वं भवति। कृञ्च इति शब्दः सिद्धः भवति। तस्मात् स्वार्थे प्रज्ञादिभ्यश्च प्रज्ञादिभ्योऽण् इत्यनेन अण् प्रत्ययः भवति। स्वार्थे नाम कृञ्च एव क्रौञ्चः। तर्हि कृञ्च शब्दात् स्वार्थे अणप्रत्यये आदिवृद्धौ क्रौञ्च अक्रौञ्च विभक्तिकार्ये कृते क्रौञ्चः इति प्रयोगः सिद्धः भवति। सः कश्चन पर्वतविशेषः इति अत्र कथयन् अस्ति एषः। क्रौञ्च पक्षी अपि भवति, अत्र पर्वतत्वेन उच्यमानम् अस्ति। तदर्थं पुराणप्रसङ्गः द्रष्टव्यः। क्रौञ्चस्य पर्वतस्य दारणः तद् धारयति, तस्य विदारणं करोति। तत्र दृ इति धातोः णिजन्तात् धातोः ल्यु प्रत्ययः भवति। दृ णिच् ल्यु धातोः वृद्धिः। दारि रपरसति च सा वृद्धिः भवति। दारि अ, यु दारि अन योरणाकौ योरनाकौ ततः हणेर्णिटि दार अन नाम लोपः भवति। दार अन दारन णत्वे अट्कुवाङ् इत्यादि णत्वे दारण ततः षष्ठी समासः क्रौञ्चस्य धारणः क्रौञ्चधारणः एवं तस्य एका एषा आख्या भवति। एवञ्च मान्यः इमानि सप्तदशनामानि अत्र कार्तिकेयस्य अस्माभिः पठितानि भवन्ति। अद्यतनपाठं पुरस्कृत्य भवतां कश्चन प्रश्नश्चेत् कृपया वदन्तु मान्य। महोदय नमस्ते। नमो नमः। हाँ नमस्ते महोदय। यः महोदय पचादिगण अस्ति महोदय, तत्र महोदय ये शब्द पाठिता महोदय, ते केवल धातुभ्यः अच् इति प्रत्यय विधानं कृत्वा एव पाठिता महोदय, अपि च उपपद समासं कृत्वा एव तत्र पाठिता? कुत्र पचादिगण? आम् महोदय, पचादिगण तत् तत् महोदय। यदा अत्र कुमार इति शब्दः प्रकारान्तरेण उपपदसमासं कृत्वा अत्र लिखितः न महोदय। एकक्षणं तत्र महोदय केन सूत्रेण महोदय एकक्षणं उ इत्यस्य उपपदस्य विधानं? कांश्चन क्षणान् प्रतीक्षताम्। किमपि बहिः एतद् अस्तु महोदय। उदग्रयानं गच्छदस्ति, हेलिकाप्टर् किमपि न श्रूयते। अ, हा अधुना गतं, वदन्तु वदतु। मम प्रश्नः अस्ति महोदय, हम्म। पचादिगण यः गण अस्ति तत्र उपपदसमासं कृत्वा अपि अ, शब्दान् स्थाप्यन्ते महोदय? प्रायः केचन शब्दाः पठिताः, सर्वे तु न। यथा अहं स्मरामि तत्र जनार्दन इति एकः शब्दः अस्ति, तत्र उपपदसमासः अस्ति इति पश्यतु, अहं दर्शयामि। उपपदसमासयुक्ताः अपि शब्दाः पठिताः, तद् विना अपि तत्र शब्दाः पठिताः। यथा अत्र पश्यतु भवान्, पचादिः इति अस्ति खलु। अत्र पश्यतु, कुत्र जनार्दनः इति आसीत् खलु। हा पश्यतु, जनार्दनः, मधुसूदनः, मधुं सूदयति, विभीषणः, चित्तविनाश, एवं समस्तपदानि अपि दृश्यन्ते। हा समस्तपदानि, हा नाम साक्षात् धातवः अपि दृश्यन्ते। यथा नन्दनः ल्युडन्तः धातुः अस्ति, मदनः, दूषणः, एवं तत्र
समस्तपदानि अपि दृश्यन्ते, अपि च एषः आकृतिगणः अस्ति। अतः लक्ष्यानुरोधेन प्रकृते वयं शुद्धं धातुमपि गृहीतुं शक्नुमः अचं कर्तुं, किञ्च उपपदसमासादिप्रयोगमपि अन्तर्भावयितुं शक्नुमः। एवं विवेकः करणीयः महोदय। अस्तु इत्युक्ते महोदय यदि अत्र जनार्दन अस्ति नो चेत् हम्म, मधुसूदन अस्ति हम्म। महोदय, तत्र मधुसूदन इत्युक्ते विग्रहवाक्यं भवेत् मधुं सूदयति। किमपि तत्- एतादृशं, तत्र महोदय कश्चित् विशेषसूत्रम् अस्ति महोदय येन मधु इति उपपदं विधीयते। न न, यथा महोदय उप कुम्भं करोति इति, तत्र कुम्भम् इति कर्मणि अन् इत्यनेन हा हा तत्र कुम्भम् इति उपपदं स्वीकरणीयः। हा तो अत्र महोदय मधु इति उपपदं केन सूत्रेण आगच्छति महोदय, हा, नास्ति अत्र महोदय? तदेव न न, तदेव यदि तु वयं कर्मण्यण इति व्यवस्थां स्वीकुर्मः, तर्हि तु प्रकृते अ, किम् इत्युच्यते, अणप्रत्ययेन भाव्यं। यदि कर्मण्यण इत्यनेन व्यवस्थां वयं वदामः, भवतः प्रश्नः सम्यगेव अस्ति। नाम अत्र मधुशब्दः अथवा तत्र जनार्दनः इति अस्ति खलु, तत्रापि उच्यते नाम जनं तत्र अर्दितवान् इति, अथवा अर्दयति सः जनार्दनः, मधुं सूदयति इति मधुसूदनः। अत्र उपपदसमासः वस्तुतः लक्ष्यानुरोधेन गणे पाठसामर्थ्याच्च स्वीकरणीयः। यतः उपपदनिर्धारणे किं मानकं पाणिनीये इति चेत् अ, तत्रोपपदं सप्तमी स्थम् इति किमुच्यते, अस्मिन् धातोः अधिकारे तत्र सप्तम्यन्तनिर्दिष्टं यत् पदं अ, तत् उपपदम् इत्युच्यते इति खलु तत्र वदामः। यथा कर्मण्यण, तर्हि कर्मणि इति सप्तम्यन्तम्, कर्मणि इति सप्तम्यन्तस्य प्रयोगस्य द्वारा तत्र वयं निश्चिनुमः यत् कुम्भं करोति इत्यत्र कर्मपदं यदस्ति तत् उपपदम् अस्ति। कुतः? सप्तम्यन्तनिर्दिष्टत्वात्। इदानीं तत्र मधुं सूदयति इति यदि वदामः, तर्हि तत्र मधुम् इति यद्यपि उपपदमेव भवति, जनम् अर्दयति इत्यत्र जनमिति उपपदमेव भवति, परन्तु तथापि तत्र अणः प्रवृत्तिः न भवति। तत्र गणे पाठसामर्थ्यात् तस्य जनम् अथ मधुम् इत्यादिकस्य उपपदकोटौ प्रवेशः करणीयः इति एकः विषयः। अपरः विषयः, तत्र भगवता भाष्यकारेण योगविभागेनापि बहूनि कार्याणि साध्यन्ते। इदानीं कर्मपदमेव अपेक्षितम् उपपदरूपं, किञ्च विग्रहविवक्षापि इत्थमेव अपेक्षिता यत् जनम् अर्दयति इति जनार्दनः, मधुं सूदयति इति मधुसूदनः इति इति इत्येवं रीत्या एव यदि तत्र विग्रहः अपि अपेक्षितः, उपपदमपि अपेक्षितं, किञ्च तत्र अ, अणप्रत्ययः अपि नापेक्षितः, परन्तु तत् कर्म उपपदमपि अपेक्षितं। तर्हि तदर्थं योगविभागः इत्यपि वैयाकरणानां नये कश्चन उपायः भवति। कर्मणि अण, योगविभागः, योगः नाम सूत्रं, तस्य विभागः करणीयः। योगविभागः च इष्टसिद्ध्यर्थपरकः इति शास्त्रसिद्धान्तः कश्चन वर्तते। नाम तत्र अ, अ, यदि सूत्रैः साक्षात् कार्यं न सिद्ध्यति तर्हि योगविभागेनापि वयं कार्याणि स्वीकुर्मः। अतः तथा वा अत्र एतेषां
कर्मत्वं स्वीकृत्य उपपदसमासे अन्तर्भावः करणीयः यदि साक्षात् तत्र तत्रोपपदं सप्तमीस्थम् इति सूत्रेणैव तत्र उपपदनिर्धारणं करणीयं तर्हि यतः मधु सूदयति अथवा मधु इत्याख्यं राक्षसं सूदयति एतादृश्यः व्युत्पत्तयः दृश्यन्ते तत्र कोशादिषु तत्र एतद् शब्दकल्पद्रुमं पश्यति अन्यत्र पश्यति चेत् एतादृश व्युत्पत्तयः दृश्यन्ते तर्हि तत्र कर्म उपपदमपि दृश्यते अतः एवं रीत्या तत्र निर्वाहः करणीयः उपपदनिर्धारणाय अथवा पाठसामर्थ्यात् तत्र उपपद उपपदत्वं स्वीकरणीयम् अण् नास्ति चेदपि अथवा अष्टाध्याय्यामेव कुत्र समुचितं स्थलं दृष्ट्वा योगविभागः करणीयः तेन तत्र कर्मणि उपपदे धातोः लक्ष्यानुरोधेन तर्हि सूत्रद्वयं भविष्यति कर्मणि एकम् अण् इति एकं कर्मणि एतस्य अर्थः भविष्यति कर्मण्युपपदे लक्ष्यानुरोधेन धातोः कश्चन प्रत्ययः भवति सः पचादिगणीये पचा नन्दिग्रहिपचादिबलवणेन च इत्यनेन उक्तः अच् प्रत्ययः भवति एवं रीत्या अर्थः करणीयः इति अस्तु एकः अस्तु उपायः यदि तथा व्युत्पत्तिः अपेक्षिता कथं यदि तत्र पूर्वपदस्य द्वितीया यदि अपेक्षिता अन्यथा उपायान्तराणि अपि शास्त्रे उच्यन्ते यथा मधोः सूदनः सूदयति इति सूदनः मधोः सूदनः मधुसूदनः अर्दयति इति अर्दनः जनानाम् अर्दनः इति जनार्दनः इति सम्बन्धषष्ठीं पुरस्कृत्यापि षष्ठीसमासेनापि निर्वाहाः भवन्ति परन्तु जनम् अर्दयति मधुं च सूदयति इत्यादयः तत्र प्रयोगाः सन्ति नाम एवं रीत्या व्युत्पत्तयः दृश्यन्ते तत्र उपपदनिर्धारणाय इमाः युक्तयः याः मम बुद्धौ उपस्थिताः ताः मया उक्ताः महोदय अस्तु अस्तु महोदय प्रसङ्ग प्रचलति अतः अहं पुनः पृच्छामि महोदय हेरम् इति शब्द अपि महोदय भवान् पाठितवान् आसीत् महोदय हम्म हे हेरम्बते हम्म तत्र महोदय हकारस्य सप्तमी विभक्ति अस्ति हम्म महोदय तत्र हम्म महोदय समानरीत्या चिन्तनं तत्र हम्म रम्भ इति तु महोदय चादिगण अस्ति हाँ अतः अच् प्रत्ययं कृत्वा रम्भ इति सिद्ध्यति आम् किन्तु महोदय ये योग रम्भ केन सूत्रेण इति न स्पष्टं महोदय किं केन सूत्रेण पुनः वदतु हे योग रम्भ हे रम्भ अपि हाँ महोदय तत्रापि हाँ महोदय तत्र तत्र केन सूत्रेण महोदय योग विभागः करणीयः न न तत्र तु अलुक् समासः भवति खलु आलोक समासः तु सत्यं महोदय किन्तु किन्तु आदौ तु महोदय सप्तमी विभक्ति सत्यं अस्ति न सत्यं महोदय हे तत्र हे रम्बते हे रम्बते नाम ह तत्र शिववाचकः अपि पठितः आसीत् तत्र शब्दं करोति अथवा हः शब्दः रणवाचकः अपि अस्ति तत्र यः शब्दं करोति सः हे रम्बः इति तत्र व्युत्पाद्यते हा तर्हि तत्र सप्तमी कथम् इति शङ्का वा भवतः का शङ्का महोदय महोदय मम शङ्का अस्ति अत्र अत्र अपि उपपादसमासः अस्ति यतोहि विग्रहवाक्यम् अस्ति हे रमते हम्म अतः महोदय सप्तमी विभक्ति अत्र केन सूत्रेण प्रकल्पते महोदय हा अच्छा सप्तमी विभक्तिः केन सूत्रेण भवेत् इति वा यथा महोदय कुम्भं करोति तत्र कर्मणि अन् इत्येव कुम्भं द्वितीया विभक्ति हम्म। अत्र हे इति महोदय केन सूत्रेण सप्तमी विभक्ति इति मम तथा तथा अस्तु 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 अत्र तु पश्यतु ह इति रणवाचकः वा शिववाचकः वा कथञ्चिदपि यदि अस्ति तर्हि तत्र तस्य अधिकरणसप्तमी भवति आधारोऽधिकरणं सप्तम्यधिकरणे तावदेव तत्तु सत्यं महोदय अग्रिमं प्रश्नः अस्ति महोदय यदि हे इति अधिकरण अस्ति हम्म। तर्हि केन सूत्रेण अत्र उपपदसमासः कृतः महोदय ओ तथा वा हा। आमाम् महोदय आम् तर्हि उपपदे मानकं किम् इति भवान् चिन्तयति इति भवान् वदति यतः अस्माभिः प्रत्ययः तु तत्र अच् क्रियते केन क्रियते नन्दिग्रहीपचादिभिः ल्युणिन्यचः इत्यनेन क्रियते तर्हि तदेव यदि वयं तत्र अचं कुर्वन्तः स्मः समीचीनं तर्हि तत्र गणे पाठनिवेशकारणादेव हे इत्यस्य उपपदत्वं ग्राह्यम्
अत्र च गणः आकृतिगणः, अतः आकृतिगणत्वात् अत्र उपपदसमासः स्वीकरणीयः। यथा वयं व्युत्पत्तिं तथा वदन्तः स्मः खलु, हे रम्बते इति। अपि च अन्यः योगविभाग विषयः अपि अस्ति। यत् सप्तम्यन्तानि यथा कर्मणि इत्यनेन तत्र किं कर्म इति उपपदं स्वीक्रियते सप्तम्यन्तनिर्देशेन। तद्वत् एतदपि अस्ति खलु, सप्तमी शब्दः कुत्रचित् उपपदनिर्धारणे श्रूयते। यथा एतत् पश्यतु भवान्, सूत्रं प्रसिद्धम् अस्ति। हाँ। किमस्ति, सप्तम्यां जनेर्डः, प्रायः तथैव अस्ति खलु, सप्तम्यां सप्तम्यां जनेर्टः। अत्र पश्यतु, सप्तम्यां चोपवीडरुदकर्षे, एतदपि पश्यतु, उपपदसमासक्षेत्रस्य एव सूत्रद्वयमस्ति। अत्रापि तर्हि योगविभागः कल्पनीयः। पश्यतु, सप्तम्यन्ते उपपदे जनेर्धातोः डप् प्रत्ययः भवति। अतः अत्र सप्तम्याम् इति एकं सूत्रं कुर्मः, जनेर्डः इति अपरं सूत्रं कुर्मः, तर्हि अर्थः भविष्यति सप्तमी उपपदे अपि धातुभ्यः लक्ष्यानुरोधेन केचन प्रत्ययाः भवन्ति। एषः अपि एकः उपायः अस्ति। एषः एकः उपायः। अन्यः उपायः गणे पाठसामर्थ्यात्, पचादिगणस्य आकृतिगणत्वात् तत्र लक्ष्यानुरोधेन सप्तम्यन्तं निर्दिष्टं हे इत्यादिकमपि उपपदकोटौ प्रविशति इति भावः। एवं विवेकः करणीयः। अस्तु अस्तु महोदय। इत्युक्ते महोदय हेरम् इति पचादिगण आकृतिगण गणम् इति हाँ, स्वीकृत्य तत्र स्थापनं कर्तुं शक्यते हाँ, अथवा एवम्। योगविभागः। अथवा योगविभागः। हाँ, अस्तु महोदय, अस्तु यतः महोदय, धन्यवादः। अन्यथा अहं चिन्तयामि साक्षात् हेरम्ब इति साधनाय तत्र किमपि सूत्रं न कृतमस्ति सूत्रकारेण। अतः तत्र एतादृशाः उपायाः एव अस्माभिः आश्रयणीयाः भवन्ति इति अस्ति विवेकः। तथापि उत्तमः प्रश्नः। एवं रीत्या तत्र निश्चयः करणीयः भवति। अस्तु महोदय, पुनः एकः प्रश्नः हाँ, अन्यपि अस्ति महोदय। यथा बहुलम्, अत्र बहुल इति शब्दः हाँ, कृतिका हाँ, इति स्वीक्रियते महोदय। यथा सामान्यं सूत्रं दृश्यते अष्टाध्याय्यां बहुलं छन्दसि महोदय, तत्रापि व्युत्पत्ति समानरीत्या न महोदय, बहुन् लाति इति बहुलं। हाँ, बहून् अर्थान् लाति इति बहुलम्। आ, अस्तु अस्तु महोदय। अत्रापि बहुल तादृशी एव व्युत्पत्तिः, परन्तु बहु किं लान्ति इमाः बहुलाः कृत्तिकाः, तदर्थं पुराणप्रसङ्गः मृग्यः अन्वेष्टव्यः। अस्तु महोदय, धन्यवादः महोदय। अस्तु, अन्यः कोऽपि प्रश्नः वा? अस्तु, तर्हि मङ्गलं कुर्मः इति भावयामि। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे ऊनचत्वारिंश एष पाठः अथवा 29 एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, श्रोतृभ्यः भवद्भ्यः नमः। धन्यवादः महोदय।